नीतसुग्रीवमैत्री तदनु हनुमता दुन्दुभे कायमोच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुवितयुगपत्पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोन् यतमतुलबलं वालिनं व्याजभृत्या वर्षावेलामनैषीत् विरहतरलितस्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभयिता व्यूहितां वाहिनीं तां वृक्षाणां वीक्ष्य दिक्षु द्रुतमतदयिता मार्गणायावनम्रां सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः पद्वार्ता कर्णनोद्यद् गरुदुरुजव सम्पाति सम्पाति वाक्या प्रोतीर्णाणोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयं प्रक्षुद्योद्यानमक्ष क्षपणचरणरणसोढबन्धोदशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते। त्वं सुग्रीवाङ्गदादि प्रबलकपि च मोचक्रविक्रान्तभूमि चक्रो अभिक्रम्य पारे जलधि निशिचरेन्द्रानुजाश्रीयमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थरोषा प्रास्ताग्नेयास्त्रतेजस्त्रस दुदगिरलब्धवान् मध्यमार्गम् केशैराशान्तरोपाहृतगिरिनिकरे सेतुमाधाप्य यातो यातूर्ण्यार्मद्यदंश्रा नकशिकरिशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्ति प्रहृति गलदु सुर्वात जानीत शैला घ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादं मायाक्षोभेषु वै भीषणवचनवृतस्तम्भन कुम्भकर्णं सम्प्राप्तं कम्पितो वीतलमखिल च मूभक्षिणं वक्षिणो स्वं गृह्णन् जम्भानि सम्प्रेषिता रथकवचौ रावणेनाभियोध्यन् ब्रह्मास्त्रेणास्य बिन्धन् गलदतिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवित समरमृतैरक्षतैरुक्षसङ्घैः लङ्काभर्ता च साकं निजनगरमहासप्रिय पुष्पकेण प्रीतो दिव्याभिषेकैर् समधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्थय शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूत सीतासुतौ ते वाल्मीके स्वस्तुतोद्गापिता मधुरकृते राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालार्तितो भूः हेतो सौमित्रिघाति। स्वयमत सरयो मग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवम् विश्लेषाते निरागस्य जनमपि भवेत् कामधर्मातिसत्या नो चेत् स्वात्मानुभूतेः।